ઘરનું પણ એટલા રૂડા સંસ્કાર છે ને એનું કામ લાગે વર્ષો સુધી ડુંગળી લસણ ખાધું નહીં. હા, બહુ પૈસા ओम केशवाय नमः स्वाहा ओम नारायणाय नमः स्वाहा ओम माधवाय नमः स्वाहा पुष्पाणि च समर्पयामि धूपं दीपं समर्पयामि धूपोऽयं प्रतिगृह्णात् धूपमाघ्रापयामि दयमां रक्ष सर्वदुष्टेभ्यो ओम फट् स्वाहा ओम नमो हनुमते मम सर्वकार्येषु ज्वल महा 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 सकल भूत प्रेत दमनाय स्वाहा ओम दय नृसिंहाय हां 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 भूत प्रेत दमनाय स्वाहा ओम दक्षिणमुखे पंचम